श्रीमद्भागवत महापुराणं चतुर्थस्कन्धः अथ चतुर्विंशोऽध्यायः नान्गावद् स्कन्धम् 24வது அத்தியாயம் பிருத்துவின் வம்சாவளி ருத்ரர் பிரச்சேதசர்களுக்கு செய்த உபதேசம் ஸ்ரீ ருத்ரகீதை ருத்ரகீதம் ஸ்லோகா 27 79 வரை மைத்ரேய உவாச்ச विजिताश्वोऽधिराजासीत् पितुपुत्रः प्रतुश्रवाः यवीयोभ्यो ततात् काष्ठा भ्रातृभ्यो भ्रातुवत्सलः हर्यक्षायादिशत् प्राचीं धूम्रकेशाय दक्षिणां प्रतीचिमृकसंज्ञाय धुर्यान्द्रविनसे विभुः अन्तर्धानगतिं शक्रा लब्ध्वान्तर्धानसंज्ञितः अपत्यत्रयमाधत्त शिखण्डिन्यां सुसम्मतं पावकपवमानश्च सुचिरित्यग्नयः पुरा वसिष्ठशापात् उत्पन्नाः पुनर्योगगतिं गताः अन्तर्धानो नभस्वत्यां हविर्धानमविन्दत य इन्द्रम् अश्वहर्तारं विद्वान् अपि न जग्निवान् राज्ञा वृत्तिं करादान दण्डशुल्कादिदारुणां मन्यमानो दीर्घसत्र व्याजेन विससर्जः तत्रापि हंसं पुरुषं परमात्मानमात्मदृक् यजंस्तल्लोकतामाप कुशलेन समाधिना हविर्दानाधविर्धानि विदुरासूतषट्सुतान् बर्हिषदं गयं शुक्लं कृष्णं सत्यञ्जितव्रतं बर्हिषत्सु महाभागो आविर्दानिः प्रजापतिः क्रियाकाण्डेषु निष्णातो योगेषु च गुरुत्वः यस्येदन्देवयजनम् अनुयज्ञं वितन्वतः प्राचीनाग्रैकुशैरासीत् आस्तृतं वसुधाधलं सामुद्रीं देवदेवोक्तामुपयेमेष तद्धृतिं यां वीक्ष्य चारु सर्वाङ्गीं किशोरीं शुष्वलङ्कृतां परिक्रमन्तीम् उद्वाहे चकमेऽग्निशुकीमिव विबुधासुरगन्धर्वमुनिसिद्धनरोरगाः विजिताः सूर्यया दिक्षु क्वणयन्त्यैव नूपुरैः प्राचीनबर्हिषः पुत्राः शतधृत्यां दशाभवन् तुल्यनामव्रताः सर्वे धर्मस्नाताः प्रचेतसः पित्रातिष्ठा प्रजासर्गे तपसेर्नवमाविशन् दशवर्षसहस्राणि तपसार्चंस्तपस्पतिं यदुक्तं पतिदृष्टेन गिरिशेन प्रसीदता तद्ध्यायन्तो जपन्तश्च पूजयन्तश्च संयताः विदुर उवाच प्रचेतसां गिरित्रेण यतासीत् पतिसङ्गमः यदुताह हरप्रीतस्तन्नो ब्रह्मन्वदार्थवत् सङ्गमः खलु विप्रर्षे शिवे नेहशरीरिणां दुर्लभो मुनयो दद्युः असङ्गात्यम् अभीप्सितम् आत्मा रामोऽपि यस्त्वस्य लोककल्पस्य राधसे शक्त्या युक्तो विचरति घोरया भगवान् भवः मैत्रेय उवाच प्रचेतसः पितुर्वाक्यं शिरसाधाय साधवः दिशं प्रतीचीं प्रययुस्तपस्या धृतचेतसः समुद्रमुपविस्तीर्णम् अपश्यन् सुमहत्सरः महन्मन इव स्वच्छं प्रसन्नसलिलाशयं
नीलरक्तोत्पलाम्भोजकह्लारेन्दीवराकरं हंससारसचक्राह्वकारण्डवनिकूजितं मत्तभ्रमरसौस्वर्यहृष्टरोमलताङ्ग्रिपं पद्मकोशरजो दिक्षु विक्षिपत्पवनोत्सवं तत्र गान्धर्वमाकर्ण्य दिव्यमार्गमनोहरं विसिस्म्यो राजपुत्रास्ते मृदङ्गपनवाद्यनो तर्ह्येव सरसस्तस्मान्निष्क्रामन्तं सहानुगम् उपगीयमानम् अमरप्रवरं विबुधानुगैः तप्तहेमनिकायाभं शितिकण्ठं त्रिलोचनं प्रसादसुमुखौ वीक्ष्य प्रणेमुर्जातकौतुकाः सतान् प्रपन्नार्तिहरो भगवान् धर्मवत्सलः धर्मज्ञानशीलसम्पन्नान् प्रेतः प्रीतानुवाचः ರುದ್ರಸ್ತುತಿ ಆರಂಭಿಕ್ಕಿರದು. ಶ್ರೀರುದ್ರ ಉವಾಚ ಯೂಯಂ ವೇದಿಶತಃ ಪುತ್ರ ವಿದಿತಂ ವಶ್ಚಿಕೀರ್ಷಿತಂ ಅನುಗ್ರಹಾಯ ಭದ್ರಂ ವ ಏವಂ ಮೇ ದರ್ಶನಂ ಕೃತಂ ಯಃ ಪರಂ ಬ್ರಹ್ಮಸತ್ ಸಾಕ್ಷಾತ್ ತ್ರಿಗುಣಾಜೀವ ಸಂಹಿತಾತ್ ಭಗವಂತಂ ವಾಸುದೇವಂ ಪ್ರಪನ್ನಃ ಸ ಪ್ರಿಯೋ ಹಿ ಮೇ ಸ್ವಧರ್ಮನಿಷ್ಠಶತಜನ್ಮಭಿಃ ಪುಮಾನ್ ವಿರಿಂಚತಾಮೇತಿ ತತಃ ಪರಂ ಹಿ ಮಾಂ ಅವ್ಯಾಕೃತಂ ಭಾಗವತೋऽಥ ವೈಷ್ಣವಂ ಪದಂ ಯತಾಹಂ ವಿಭುತಾಃ ಕಲಾತ್ಯಯೇ ಅತಃ ಭಾಗವತಾ ಯೂಯಂ ಪ್ರಿಯಾಸ್ಥ ಭಗವಾನ್ ಯತಾ ನಮದ್ಭಾಗವತಾನಾಂಚ ಪ್ರೇಯಾನನ್ಯೋಸ್ತಿ ಕರ್ಹಿಚಿತ್ ಇದಂ ವಿವಿಕ್ತಂ ತ್ಯಕ್ತವ್ಯಂ ಪವಿತ್ರಂ ಮಂಗಳಂ ಪರಂ ನಿಶ್ರೇಯಸಕರಂ ಚಾಪಿ ಶೂಯತಾಂ ತದ್ವದಾಮಿ ವಃ. ಮೈತ್ರೇಯ ಉವಾಚ ಇತ್ಯನುಗ್ರೋಶ ಹೃದಯೋ ಭಗವಾನಾಹತಾನ್ ಶಿವಃ ಬದ್ಧಾಂಜಲೀನ್ ರಾಜಪುತ್ರ ನಾರಾಯಣ ಪರೋ ವಚಃ. ಶ್ರೀರುದ್ರ ಉವಾಚ जितं त आत्मविद्धुर्य स्वस्तये स्वस्तिरस्तु मे भवताराधसाराद्धं सर्वस्वा आत्मने नमः. नमः पङ्कजनाभाय भूतसूक्ष्मेन्द्रियात्मने वासुदेवाय शान्ताय कूटस्थाय स्वरोचिषे संकर्षणाय सूक्ष्माय दुरन्धायान्तकाय च नमो विश्वप्रबोधाय प्रद्युम्नायान्तरात्मने नमो नमो अनिरुद्धाय ऋषिकेशेन्द्रियात्मने नमः परमहंसाय पूर्णाय निभृतात्मने स्वर्गापवर्गद्वाराय नित्यं शुचिछदे नमः. नमो हिरण्यवीर्याय चातुर्होत्राय तन्तवे नम ऊर्जयिषेत्रय्याः पतये यज्ञरेधसे तृप्तिदाय च जीवानां नमः सर्वरसात्मने सर्वसत्त्वात्मदेहाय विशेषाय स्तवीयसे नमस्त्रैलोक्यपालाय सह ओजो बलाय च अर्थलिङ्गाय नभसे नमोऽन्तर्बहिरात्मने नमः पुण्याय लोकाय अमुष्मै भूरिवर्चसे प्रवृद्धाय निवृत्ताय पितृदेवाय कर्मणे नमो धर्मविपागाय मृत्यवे दुःखदाय च नमस्त आशिषामीश मनवे कारणात्मने नमो धर्माय बृहते कृष्णाय कुण्ठमेधसे पुरुषाय पुराणाय सांख्ययोगेश्वराय च शक्तित्रयसमेताय मीडुषेऽहं कृतात्मने चेत आहूतिरूपाय नमो वाचो विभूतये
दर्शनं नोदिदृक्षूणां देहि भागवतार्चितं रूपं प्रियतमं स्वानां सर्वेन्द्रियगुणाञ्जनं स्निग्धप्रावृड्घनश्यामं सर्वसौन्दर्यसङ्ग्रहं चार्वायतचतुर्बाहुं सुजातरुचिराननं पद्मकोशपलासाक्षं सुन्दरभ्रूसुनासिकं सुद्विजं सुकपोलास्यं समकर्णविभूषणं प्रीतिप्रहसिताभाङ्गमलकैरुपशोभितं लसत्पङ्कजकिञ्जल्कदुकूलं मृष्टकुण्डलं स्फुरत्किरीटवलयहारनूपुरमेखलं शङ्खचक्रगदा पद्मं मालामन्युत्तमर्दिमत् सिंहस्कन्दद्विशोभिप्रत् सौभगग्रीवकौस्तुभं श्रियानपायिन्याक्षिप्त निकषास्मोरसोल्लसत् पूररेचकसंविघ्नवलिवल्गुतलोदरं प्रतिसङ्ग्रामयद्विश्वं नाभ्यावर्तकभीरया श्यामश्रोण्यतिरोचिष्णु दुकूलस्वर्णमेकलं समचार्वङ्घ्रिजङ्घोरु निम्नजानुसुदर्शनं पदाशरत्पद्मपलाशरोचिषा नकत्युभिर्नो अन्तरगं विधुन्वता प्रदर्शयस्वीयम् अपास्तसाद्वसं पदं गुरो मार्गगुरुस्तमोजुषाम् एतत् रूपमनुध्येयम् आत्मशुद्धिमभीप्सतां यद्भक्तियोगो अभयतः स्वधर्मम् अनुतिष्ठतां भवान् भक्तिमता लभ्यो दुर्लभः सर्वदेहिनां स्वराज्यस्याप्यभिमत एकान्तेनात्मविद्गतिः तं दुराराध्यमाराध्य सतामपि दुरापया एकान्तभक्त्या को वाञ्छेत् पादमूलं विना बहिः यत्र निर्विष्टमरणं कृतान्तो नाभिमन्यते विश्वं विध्वंसयन् वीर्यशौर्यविस्फुजितभ्रुवा क्षणार्धेनापि तुलयेन स्वर्गं न पुनर्भवं भगवत्सङ्गिसङ्गस्य मर्त्यानां किमुताशिषः अथानकाङ्ग्रेस्तव कीर्तितीर्थयोरन्तर्बहिस्नानविधूतपाप्मना भूतेष्वनुक्रोशसुसत्त्वशीलिनां स्यात्सङ्गमोऽनुग्रह एष नस्तव न यस्य चित्तं बहिरर्थविभ्रमं तमोगुहायाञ्च विशुद्धमाविशत् यद्भक्तियोगानुगृहीतमञ्जसा मुनिर्विचष्टे ननु तत्र दे गतिं यत्रेदं व्यज्यते विश्वं विश्वस्मिन्नवभाति यत् तत्त्वं ब्रह्म परं ज्योतिराकाशमिव विस्तृतं यो माययेदं पुरुरूपया सृजत् बिभर्ति भूयः क्षपयत्यविक्रियः यद्भेदबुद्धिः स दिवात्मदुःस्थया तमात्मतन्त्रं भगवन् प्रतीमहि क्रियाकलापैरिदमेव योगिनः श्रद्धान्विताः साधु यजन्ति सिद्धये भूतेन्द्रियान्तःकरणोपलक्षितं वेदे च तन्त्रे च त एव कोविदाः त्वमेक आद्यः पुरुषः सुप्तशक्तिस्तया रजःसत्त्वतमो विभिद्यते महानहं खं मरुदग्निवर्धराः सुरर्षयो भूतगणा इदं यतः सृष्टं स्वशक्त्येदमनुप्रविष्टश्चतुर्विधं पुरमात्मांशकेन अतो विदुस्तं पुरुषं सन्तमन्तर् भुङ्क्ते ऋषिकैर्मधुसारगम्यः स एष लोकानतिचण्डवेगो विकर्षसि त्वं खलु कालयानः
भूतानि भूतैरनुमेय तत्त्वो गणावलिर्वायुरिवाविशह्यः प्रमत्तमुच्चैरिति कृत्य चिन्तया प्रवृद्धलोभं विषयेषु लालसं त्वमप्रवत्तः सहसा बिभद्यसे शुल्लेलिहानो अहिरिवाकुमन्दकः कस्त्वत्पदाब्जं विजहाति पण्डितो यस्तेवमानव्ययमानकेतनः विशङ्कयास्मद्गुरुरर्चति स्म यत् विनोपपत्तिं मनवश्चतुर्दश अत त्वमसि नो ब्रह्मन् परमात्मन् विपश्चितां विश्वं रुद्रभयत्वस्तम् अकुतश्चिद्भयागतिः इदं जपत भद्रं वो विशुद्धा नृपनन्दनाः स्वधर्मम् अनुतिष्ठन्तो भगवत्यर्पिताशयाः तमेवात्मानमात्मस्थं सर्वभूतेष्वस्थितं पूजयध्वं गृह्णन्तश्च ध्यायन्तश्चासगृद्धरीं योगादेशमुपासाद्य धारयन्तो मुनिव्रताः समाहितधियः सर्व एतदभ्यसदातृताः इदमाह पुरास्माकं भगवान् विश्वसृक्पतिः भृक्वादीनामात्मजानां सिसृक्षुः संसिसृक्षतां ते वयं नोदिताः सर्वे प्रजासर्गे प्रजेश्वराः अनेन ध्वस्ततमसः सिसृक्ष्मो विविधाः प्रजाः अतेदं नित्यदा युक्तो जपन्नवहितः पुमान् अचिच्राश्रेय आप्नोति वासुदेवपरायणः श्रेयसामिह सर्वेषां ज्ञानं निःश्रेयसं परं सुखं तरति दुष्पारं ज्ञाननौर्व्यसनार्णवं य इमं श्रद्धया युक्तो मद्गीतं भगवत्स्तवम् अधीयानो दुराराध्यं हरिमाराधयत्यसौ विन्दते पुरुषो मुष्माद्यद्यदिच्छद्य सत्वरं मद्गीतगीतात् सुप्रीताः श्रेयसाम् एकवल्लभात् इदं यः कल्य उत्थाय प्राञ्जलिश्रद्धयान्वितः शृणुयाशावयेन्मर्त्यो मुच्यते कर्मबन्धनैः गीतं मयेदं नरदेवनन्दनाः परस्य पुंसः परमात्मनस्तवं जपन्त एकाग्रधियस्तपो महत् चरत्वमन्ते तत आप्स्यतेप्सितम् रुद्रस्तुति நிறைவடைகிறது. इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां चतुर्थस्कन्धे रुद्रगीतं नाम चतुर्विंशोऽध्यायः. हरे नमः हरे नमः हरे नमः. गोपिका जीवनस्मरणं गोविन्दा गोविन्दा.